धर्मेंद्र शास्त्री जी स्वस्ति वाचन सुनाइएगा। हरे ओम स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्रवा मरुतः प्रसीदमातरः शुभं भावानो विदते सुजग्मयः अग्निजिह्वा मनवः सूर्यचक्षुषोर्विश्वे नो देवा अवसागमन्यं भद्रं कर्णेभिः शृणुयामु देवा भद्रं पश्येमाशाभिर्जित्रा नचक्राजर्सन्तनो नाम पुत्रासो यत्रं पितरो भवन्ति मानो मध्यारीरिषिदायुगन्त्योः अदितदेव अदितिरन्तरिक्षमदितिर् माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितजातमदितजनित्वम् ओम द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः शमीयसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः शान्तिर्भवतु।